अभिवादये अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राष्ट्रिय पंचायत पुरस्कारान् प्रदद्यात्। विभिन्न श्रेणीषु 45 विजेतृभ्यः प्रदास्यन्ते एते पुरस्काराः। प्रधानमंत्री मोदी ऐषमः स्मार्ट इंडिया हैकाथॉन इत्येतस्य राष्ट्रव्यापी उपक्रमस्य निर्णायकक्रमे युवनवाचारकर्तृभिः समं कुर्यात् संवादम्। प्रधानमंत्री तत्र जनसमूहमपि सम्बोधयेत्। संसदः सदनद्वये महत्वपूर्णानि विधायिकार्याणि सूचीबद्धानि। राज्यसभायाम् एकं, लोकसभायां च विधेयकद्वयं चर्चायै उपस्थाप्येत। इस्राएल देशेन सीरिया देशे कृतं भीषणं विस्फोटाक्रमणं। प्रधानमंत्री बेंजामिन नेतन्याहू उक्तवान् यत् सीरिया देशस्य सामरिकसैन्यक्षमताः कथमपि दुष्टानां यथा आधिपत्ये न भवेत् तथा कुर्मः। विश्व शत्रुंजय प्रतियोगितायाम् अद्य भवेत् त्रयोदशी स्पर्धा। खेलितेषु 12 चक्रेषु गुकेश लिरेन इत्यनयोः समीपे सन्ति समानाङ्काः। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य सायं दृश्यश्रव्यतन्त्रमाध्यमेन ऐषमः स्मार्ट इंडिया हैकाथॉन इत्येतेन राष्ट्रव्याप्युपक्रमेण सम्बद्धैः युवनवाचारकर्तृभिः समं संवादं कुर्यात्। एतस्य उपक्रमस्य निर्णायके क्रमे प्रायः भूयोपि 1300 छात्रदलानि सहभागितां समाचरेयुः। अत्रावसरे प्रधानमंत्री मोदी दलानि सम्बोधयेत्। अवधेयं यत् स्मार्ट इंडिया हैकाथॉन इत्येतस्य उपक्रमस्य 7मं संस्करणं देशस्य 51 प्रमुखेषु केन्द्रेषु समारप्स्यते। एतस्य सॉफ्टवेयर इति संस्करणम् अनुक्रमं 36 होरापर्यन्तं प्रवर्तयिष्यते। अथ हार्डवेयर इति संस्करणं डिसेम्बर मासस्य 11तः 15 दिनाङ्कं यावत् प्रवर्तयिष्यते। एतस्मिन् वर्षे 54 मन्त्रालयैः, विभागैः, राज्यप्रशासनैः, सार्वजनिकोपक्रमैः अथ उद्योगैः प्रायः भूयोपि 250 समस्यानां विवरणानि प्रस्तुतं गतानि। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रीय पंचायत पुरस्कार प्रदान समारोहे कुर्यात् सहभागिताम्। नवदिल्ल्याम् आयोक्ष्यमाणे एतस्मिन् समारोहे विभिन्नवर्गेषु 45 पुरस्कारेभ्यः विजेतृचयनं कृतमस्ति। एषः पुरस्कारसमारोहः शासनपक्षतः सामुदायिकविकासे क्रियमाणाम् उपलब्धीनां व्यापकं परिदृश्यं सङ्केतयति। तत्रैव एतस्मिन् अवसरे पञ्चायतीराज मन्त्रालयस्य राज्यमन्त्रिणं NP सिंह बघेल इत्येतं समेत्य अनेके गणमान्याः तत्र उपस्थिताः भवेयुः। संसदः शीतकालिकसत्रावधौ अद्य लोकसभायां विधेयकद्वयं चर्चायै उपस्थापितं भवेत्। तावत् लोकसभायाम् ऐषमः रेल संशोधनविधेयकम् अवलम्ब्य चर्चा प्रवर्तिता स्यात्। सममेव लोकसभायाम् ऐषमः आपत्प्रबन्धन संशोधनविधेयके चर्चा भवेत्। तत्रैव राज्यसभायाम् अद्य ऐषमः बैंक संबंध विधि संशोधन विधेयकम् अवलम्ब्य प्रवर्तमाना चर्चा अग्रे सारिता भवेत्। एतदतिरिच्य उभयोः सदनयोः प्रश्नकालावधौ विभिन्न मन्त्रालयैः अनेके महत्वपूर्णाः प्रश्नाः प्रक्ष्यन्ते इति।
जॉर्ज सोरोस इत्येतस्य कांग्रेस नेतृत्वस्य च मध्ये कथितः सम्बन्धविषयः ह्यः संसदि शासनपक्षतः उत्थापितं गतः। राज्यसभायां सदनस्य नेता जेपी नड्डा इत्यसौ सम्बन्धम् एतं देशस्य आन्तरिकसुरक्षायै भेदकत्वेन निरूपितवान्। अपरत्र संसदीयकार्यमन्त्री किरेन रिजिजूः अपि कांग्रेस दलमभिलक्ष्य उक्तवान् यत् जॉर्ज सोरोस इत्येतस्य कांग्रेस नेतृत्वस्य च मध्यगतं कथितं सम्बन्धविषयं सर्वे जानन्ति। अथ जॉर्ज सोरोस इत्येतत् तु अधुना भारतं मुक्तकण्ठेन तर्जयत् अस्ति। तत्पक्षतः तु भारतस्य अर्थव्यवस्थायाः विनाशार्थं $1 बिलियन मितं धनमपि विनियोजितमस्ति इति सबलं श्रूयते। विषयः एषः अतीव गभीरः अस्ति। अतः अधुना भारतीय जनता पार्टी इत्येतस्य एव दलस्य विषयः एषः न, अपि तु सम्पूर्णस्य देशस्य अयं विषयः अस्ति इति अवधेयास्पदम्। ऐसी संस्थाओं से जुड़ा होना कांग्रेस पार्टी का, ऐसी संस्थाओं के साथ संलिप्त होना कांग्रेस पार्टी का, ऐसी संस्था को चेयर करना कांग्रेस की नेतृत्व के द्वारा यह बताता है कि यह देश में की आंतरिक सुरक्षा और देश की बाह्य सुरक्षा के लिए बहुत बड़ा खतरा है और इसकी फंडिंग, इसको आर्थिक रूप से मदद देने का काम यह जॉर्ज सोरोस कर रहा है। मैं जानना चाहता हूं कांग्रेस पार्टी का और जॉर्ज सोरोस का क्या रिश्ता है। राष्ट्रीय जनता दलस्य अध्यक्षः लालू प्रसाद यादवः इंडी इत्येतस्याः दलीयसंयुतेः नेतृत्वम् आलक्ष्य स्वमन्तव्यविशेषं प्रकटितवान्। ह्यः वार्ताहरान् सम्बोधयन् असौ प्रतिपादितवान् यत् इंडी इत्येतस्याः दलीयसंयुतेः नेतृत्वाय पश्चिमबङ्गालराज्यस्य मुख्यमन्त्रिपदासीना ममता बनर्जी इत्यसौ उपयुक्ता भवेत्। एतस्मिन् विषये कांग्रेसदलस्य आक्षेपस्य प्रश्ने असौ अवदत् यत् तदीयविरोधवशात् किमपि न भविष्यति इति। वस्तुतः ममता बनर्जी इत्येतस्यै एव नेतृत्वं प्रदेयम्। उसकी आपत्ति जता रही है लालू जी। कांग्रेस की जताने से नहीं होगा, ममता को दो। तो ममता जी को दे दिया जाए। हाँ, दे दे। उपराष्ट्रपतिः जगदीप धनखडवर्यः अद्य राजधान्यां नवदिल्ल्यां IMHC इत्येतस्य भारतीय सामुद्रिकरिक्थसम्मेलनस्य शुभारम्भं कुर्यात्। ध्येयं यत् भारतस्य समृद्ध सामुद्रिकरिक्थगते विकासे अथ अस्माकं देशस्य विकासे महत्त्वपूर्णा भूमिका अस्ति। एतस्मिन् द्विदिवसीये कार्यक्रमे जगतः सामुद्रिके इतिहासकाराः, पुरातत्त्वविदः अथ सामुद्रिकशोधकर्तारः सहभागितां समाचरेयुः। एतस्यां श्रृङ्खलायां केन्द्रीयपोतपरिवहनमन्त्री सर्बानन्द सोनोवालः सूचितवान् यत् प्रशासनं भारतीयसामुद्रिकरिक्थगते सम्मेलने देशस्य सामुद्रिकरिक्थं प्रदर्शयिष्यति। अथ निवेशकान् सम्बन्धक्षेत्रस्य विकाससहभागित्वेन भवितुम् आग्रहमपि कुर्यात्। बांग्लादेशे हिन्दुसमुदायविरुद्धम् अत्याचारस्य, मानवाधिकारोल्लङ्घनस्य च घटनानां विषये विश्वव्यापिनी चिन्ता अस्ति। भारतस्य विदेशसचिवः विक्रम मिसरीः ढाकानगरे भूत्वा मध्यवर्तिप्रशासकेन मोहम्मद यूनुस इत्येतेन अथ शीर्षाधिकारिभिश्च सह उपवेशनं विहितवान्। विदेशसचिवः अल्पसङ्ख्याकानां प्रपीडनस्य अथ धार्मिकस्थानेषु आक्रमणजातस्य च घटनानां विषये भारतस्य चिन्तां प्राकाशयत्। अधुना यूरोपीयसङ्घः अपि एतं विषयं यूनुस प्रशासनसमक्षम् उपस्थापितवान् अस्ति। यूरोपीयसङ्घस्य दूतः माइकल मिलर इत्यसौ ढाकानगरे मध्यवर्तिप्रशासनेन सह अपि मेलनं विहितवान्। तेन मूलभूतनागरिकाधिकाररक्षणार्थं बलं प्रदत्तं। फ्रांस देशे स्थितेन मानवाधिकारसङ्घटनेन अपि तावत् यूरोपीयसङ्घः प्रार्थितः यत् बांग्लादेशसम्बद्धम् एतं विषयं वीक्षताम् इति। बांग्लादेशे अल्पसङ्ख्यकहिन्दुसमुदायमभिलक्ष्य जायमानहिंसाचारकृत्यानां विरोधे राजधान्यां नवदिल्ल्यां हिन्दुसङ्घटनपक्षतः प्रदर्शनम् आचरितम्। एषः विरोधः तीनमूर्ति रोड इत्याख्यं मार्गं नाम प्रधानमन्त्रिसङ्ग्रहालयं यावद् अपि दृष्टिपथम् आयातः। अत्र बहुसङ्ख्यायां जनाः दृष्टिं गताः। विरोधप्रदर्शने एतस्मिन् हिन्दुसङ्घटनानां वरिष्ठनेतारः अपि उपस्थिताः जाताः। तैः सह साधवः अपि विरोधप्रदर्शने एतस्मिन् सम्मिलिताः जाताः।
विरोधान्दोलनक्रमे अप्रिया घटना कथञ्चित् न जायेत इति सुनिश्चेतुं तावत् सुरक्षास्थितिं सम्पादयितुम् अधिकारी आरक्षिबलानि तत्र नियोजितं गतानि। वस्तुतः विरोधप्रदर्शने भागं गृह्णन्तः समये अपि जनाः बाङ्ग्लादेशे हिन्दुजनानां विरुद्धं हिंसाचारादिकम् आलक्ष्य भारतप्रशासनं कठोरपदक्रमं विदध्यात् इति आग्रहं विहितवन्तः। दक्षिणपूर्ववर्ति यूक्रेन देशस्थे नगरे जापोरिज्जिया इत्यत्र रशिया द्वारा दुरापादिते एकस्मिन् आक्रमणे 3 जनाः मृताः जाताः, 16 जनाः तत्र व्रणिताः जाताः। सूचनानुसारेण अनेके जनाः आक्रमणकारेण ध्वंसिते स्थले निरुद्धाः सन्ति। विश्वशत्रुञ्जय प्रतियोगितायां भारतस्य डी गुकेशस्य अथ डिङ्ग् लिरेन् इत्येतस्य मध्ये अद्य 13शी स्पर्धा खेलिता भवेत्। सिङ्गापुर इत्यत्र अनुवर्तमानायाम् एतस्यां विश्वशत्रुञ्जय प्रतियोगितायाम् अद्यतनस्पर्धा भारतीयसमयानुसारं मध्याह्ने 2:30 समारब्धा भवेत्। ध्येयं यत् एतस्मिन् शत्रुञ्जयद्वन्द्वे साम्प्रतं यावत् 12 स्पर्धाः खेलिताः जाताः। अथ क्रीडकद्वयमपि 6-6 इति अङ्कं समर्ज्य समानस्थानं भजेते। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।